Shri भारतीय दिगंबर जैन त्रियोग आश्रम में विराजमान है मूलनायक श्री 1008 आदिनाथ भगवान की अति मनोज्ञ एवं अतिशयकारी प्रतिमा। माना जाता है कि भगवान की इस पुण्य छवि के दर्शन मात्र से ही भक्तों के सभी कष्ट दूर हो जाते हैं और उनकी सभी मनोकामनाएं पूर्ण हो जाती हैं। परम पूज्य स्थविराचार्य श्री 108 संभव सागर जी गुरुदेव एवं परम पूज्य बालाचार्य श्री 108 मोक्ष सागर जी महाराज के पावन सानिध्य एवं परम पूज्य गणनी आरिका श्री 105 पुनीत चैतन्य मती माता जी के मंगल निर्देशन में यहाँ प्रतिदिन भक्तामर बीजाक्षर मंत्रों के साथ होने वाली भगवान की अभिषेक शांति धारा में आप भी सम्मिलित होकर अपना कल्याण करें। निवेदक श्री भारतीय दिगंबर जैन त्रियोग आश्रम कमेटी, अधिष्ठाता श्री प्रदीप भैया, अध्यक्ष श्री नरेंद्र कुमार जैन गुड़गांव, कोषाध्यक्ष श्री पदम सेठी ठाणे मुंबई। आं ह्रीं श्रीं क्लीं ऐं रं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं झं झं झीं झीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमरते भगवते श्रीमते पवित्रता जलेन अभिषेक करो मे स्वाहा। ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्य। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमरते भगवते श्रीमते। ॐ ह्रीं क्रोम अस्माकं शान्तिधारा देखने वाले करने वाले सर्वभक्तजनानां सर्व सन्तोष सेठी सपरिवारस्य सर्वपापं खण्डै खण्डै जय जय दह दह पच पच पाचय पाचय। ॐ नमो रं जां ज्वीं श्रीं हं सं जं वं ह पः क्षां क्षीं क्षूं क्षैं क्षैं शं शं ष क्षीं ह्रां ह्रीं ह्रूं ह्रीं ह्रैं ह्रौं ह्रं ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमरते भगवते श्रीमते। ठ ठ अस्माकं श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यर्थं सर्व विघ्न निवारणार्थं श्रीमद्भगवत रत्न सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शांति भट्टारक पाद पद्म प्रसाद सद्धर्म श्री बलायु आरोग्येश्वर अभिवृद्धिरस्तु। सद्धर्म सशिष्य परिशिष्य वर्गा प्रसिद्धंतु नव वृषवादय श्री वर्धमान पर्यंत चतुर्विंशति अरंत भगवंत सर्वज्ञ परम मांगल नाम दे अस्माकं यमतस्य सिद्धिं तन्वन्तु सद्धर्म कार्येषु यमतस्य सिद्धिं प्रयच्छन्तु न। ओम नमरते भगवते श्रीमते श्रीमद पार्श्वतीर्थंकराय श्रीमद रत्नत्रय रूपाय दिव्य तेजमूर्ति प्रभामंडल मंडिताय द्वादशगण सहिताय अनंत चतुष्टय सहिताय संवर्षण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहिताय सचत्वारि सद्गुण संयुक्ताय परमेष्टि पवित्राय सम्यक ज्ञानाय स्वयंभूय सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोकमहिताय अनंत संसार परिमर्दनाय अनंत ज्ञान दर्शन वीर्य सुखास्पदाय त्रैलोक्यवंशकराय सत्य ज्ञानाय सत्यब्रह्मणे उपसर्ग विनाशनाय घातीकर्मण क्षयंकराय अजय अपयाम अस्माकं सर्वशेखानां सर्वप्रदेव आकांक्षा दीप मोनिका नीलिमा सदुर्ग शांतितम सर्व संजय सहस्र सदुर्ग शांतितम संतोष सेठी सर्व विघ्नपद शांतितम सर्व आपत्ति विपत्ति संकट आदि व्याधि निवारण महेश शिष्य परियस्य विघ्नपद पदम सर्व विघ्न मनीष शिष्य विघ्नपद शांतितम मम संभव सागर से व्याधिम दंतु श्री जिनाभिषेक पूजन प्रसादात् अस्माकं सर्व शेखानां सर्व दोष रोग शोक भय पीड़ा विनाशनं भवतु। ओम नमरते भगवते प्रश्नस्य दोष कलमशा दिव्य तेजमूर्ति श्री शांतिनाथाय शांति कराय सर्व विघ्न प्रणाशनाय सर्व रोग पाप मृत्यु विनाशनाय सर्व परक शुद्ध विनाशनाय सर्वैष शांति कराय। ओम ह्रां ह्रीं ह्रूं ह्रौं ह्रा स्या सर्व शांतिं तुष्टि सर्व कार्य सिद्धिं च कुरु कुरु स्वाहा। काम रति कामां बलि कामां कृतं पाम वैराम अग्निवायुभयां सर्वशत्रुविघ्नां सर्वसर्गां सर्वविघ्नां सर्वराजभयां सर्वचौदशभयां सर्वसर्पऋषिक्षादिभयां सर्वग्रहभयां सर्वदोषव्याधिनाम्रां सर्वपरमन्त्रां सर्वात्मघातां परघातां सर्वलोकं कुक्षरोगं अक्षरोगां शिरोरोगं जररोगां सर्वनरमारीं गजमारीं सर्वराज गो महिषमारीं सर्वराजमारीं सर्वसस्य वृक्ष लता गुल्म पत्र पुष्पफलमारीं सर्वराष्ट्रमारीं श्रीगुरु शाकिनी डाकिनी भयानी सर्ववेदनीयां सर्वमोहनीयां सर्वाक्षमारीं अस्माकम् अशुभ कर्म जनित दुःखानि दुष्टजनकृतान मंत्र तंत्र दृष्टि मुषिछलचित दोषान् सर्वदुष्ट देव दानवीर नर नहार योगनीकृत दोषान् सर्व अष्टकुली नागजनित विषभयानि सर्व सावरजंग वृषिक सर्पाधिकृत दोषान् सर्व सिंहाशपदाधिकृत दोषान् परशत्रुकृत मारणचटन विद्वेषण मोहन वशीकरणाधिकृत दोषान्। ओम ह्रीं अश्मभयं चक्र विक्रम शततेजबलै शरीर शांति सर्वजीवानन्दनां सर्वजनानन्दनां सर्वभव्यानन्दनां सर्वगोकुलानन्दनां सर्वराजानन्दनां सर्वग्राम नगर केटकरवट मटप पतन सर्वानन्दनां सर्वानन्दनां यस्सुखं दिशु लोकेषु व्याधिवशनवर्जितम् अभयं क्षेमारोग्यं शशिरस्तु विदतिषु शान्तिरस्तु श्रीमस्तु। जयोस्तु नित्यम् आरोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलगोत्रधनादि सदा सन्तो सद्धर्म श्री बलायु आरोग्येश्वर अभिवृद्धिरस्तु। ॐ ह्रीं श्रीं क्लीं श्रीं हरमनस्य औशानात्विते नमर्यन्ताणं रं सर्वशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्री पार्श्वनाथाय धनेन्द्र पद्मावती सहिताय ठमलार्युं स्मा स्मे स्मो स्म स्म कलिकुंड दंड स्वामी नतुल बलवीर प्रगमय अस्माकं सर्व सेवकानां शांतिधारा देखने वाले करने वाले सर्व भक्तजनानां मुनि हरिका श्रावक श्राविकानां चतुर्थ संघर्ष संतोष सेठी ललितया परिवारस्य सर्वविघ्नोपद शान्त्यताम् आपत्ति विपत्ति संकटादि व्याधि निवारण महेश परिवारस्य विघ्नोपद शान्त्यताम् आरोग्य व्रात्यतां दीप शाकांश दीप मणिक नीलम असाधिरोग शांतता विजय राणा सभे गुवाहाटी सपरे प्रवीण कुमार प्रेमलता दोषी अशोक कुशलगढ़ सपरे अशा सर्व विजेंद्र कुमार संतोष मंसूर सपरे दिनेश चंद्र मंसूर सपरे महेश रीता पवन गिरीश विवेक आशीष स बिना साक्षी सर्व परिवारस्य मनीष परिवार परिवारस्य अस्माकं सर्व भक्तजनानां मम सम्भवसागरस्य सर्वशान्तिं तुष्टिं सरकारी सिद्धितां साकिन्यादि भयोपशमनं गुरु गुरु आत्मविद्यां रक्षस परविद्यां छिन्द छिन्द भिन्द भिन्द रोम फट्। ॐ ह्रीं जीं श्रीं हं स नमो अर्यन्ताणं नमः सिद्धाणं नमो ऐर्याणं नमो जानमूलेशवशाणं नमो जनानं मयजनानं परमयजनानं सविजनानं अनन्तजनानं कोटिविदनं बीजविदनं नमः पादानं शरणं नमः समिनं सदानं संयमदानं पतेवदानं वैवदानं उजुमदनं विलम्बदनं अभिदशमनं चौदशमयनं नमः वाणी मितुकुशलानं विविधपतानं नमः विजानं नमः चाननं पणसमणानं आकाशगामिनं नमः आशिविशानं नमो डिट्टिविशानो गतवानं दिततावनं तत्ततानं मातवानं गौरतवानं गुरुगुणानं गौरपरकमणं गुरुगुणममयनं नमो अमोशेपतानं खेलोशेपतानं जलोशेपतानं विठोशेपतानं सवशेपतानं नमो बलिनं वचेबलिनं नमो कायबलिनं नमो खीरसविनं शपिशवनं औरशविनं नमो मेढसविनं अक्षिणमानसानं वडमानं ससिद्धदानं नमो भयोदो महति महावीरोड्मान बुद्धिऋषिणं ह्रां ह्रीं ह्रूं ह्रौं ह्रा अस्य उषा प्रतिचक्रे फट्विचक्राय ज्रों ज्रों नमः स्वास्माकं सर्वसेवकानां सर्वशान्तिं तुष्टिं सर्व सन्तोष ललिताय सर्व आपत्ति विपत्ति संकट आदि व्याधि निवारण शान्तिं तुष्टिं पुष्टिं मनोवाञ्छित कार्यसिद्धं इष्ट कार्यसिद्धं शत्रुभय निवारणतां सर्वजनान् आकर्षणं सर्वजनान् वशाकर्षितं सर्वकार्यसिद्धं च कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रूं ह्रीं ह्रीं ह्रौं ह्रा अस्य उषा सम्यदर्शन ज्ञान चैत्यपरीं नमः सदा स्वाहा। सम्पूजिकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र। ओम ह्रीं से भगवान के ब्रह शांति धार कलश जल फलादि हरिकम नेपामि ते स्वाहा। चलते हैं, हमारा विषय चल रहा है कर्म का। हम अपने कर्म के विशेष विचित्रता को जाने। कर्म का आश्रय कहाँ से होता है? आचार्य कहते हैं ज्ञानावरण दर्शनावरण कर्म का आश्रय किस तरह से होता है वो हमें जानना चाहिए ताकि हम ऐसे कर्म से बचे। ज्ञानावरण दर्शनावरण, ज्ञानावरण के लिए आचार्य ने कहा प्रदोष निन्वा मात्सर्य अंतराय और आशादन और उपघात, इन छह से हम कर्मों का आश्रय ज्ञानावरण कर्म का आश्रय बंद करते हैं। प्रदोष, प्रदोष माने जो विद्वान है, कोई साधु है जिन्होंने प्रवचन दिया और किसी को सुहाता नहीं है वो तत्व का प्रवचन, तो वो उसी समय प्रदोष के कारण वो कर्म का आश्रय बंद कर लेता है। निन्वा माने ज्ञान को छिपाना, जो मेरे को आता है वो दूसरों को नहीं देना, ज्ञान को छुपाना, पुस्तकों ग्रंथों को छिपा देना, ये निन्व होता है। निन्व माने उसको छिपाना, और वो ज्ञान को छिपाने वाले को निन्व के वजह से ज्ञानावरण कर्म का आश्रय उसी समय बंद हो जाता है। मात्सर्य मान कसाई से मेरे को जो आता है वो किसी को आता नहीं है। कोई बेचारा कुछ पूछने भी आया कि हमको इसका अर्थ बता दो, वो सोचता है कि मेरे से ज़्यादा विद्वान बन जाएगा, ये पंडित बन जाएगा, और वो नहीं पढ़ाता है, तो समझ लेना उसके अंदर मात्सर्य के भावना से ज्ञानावरण कर्म का तुरंत आश्रय बंद कर लेता है।